स्मरणं गोविन्द गोविन्द श्रीनिवास गोविन्द गोविन्द सद्गुरुस्वामिनः जातो यदग्ने भुवनाव्यख्यः पशुन्न गोपायर्यः परिज्मा वैश्वानर ब्रह्मणे विन्दगातुं यूयं पात स्वस्तिभिः सदा नः। मूकं करोति वाचालं पंगुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। वेङ्कटाद्रि समं स्थानं भूतले नास्ति किञ्चन वेङ्कटेश समो देवः न भूतो न भविष्यति அப்படின்னு சொல்லியிருக்கிற ரீதியில் இந்த உலகத்திலேயே வேங்கடாத்ரின்னு சொல்லக்கூடிய இந்த திருமலாவுக்கு ஈக்குவலான ஸ்தானம் கிடையாது. அப்பேற்பட்டதான இந்த ஸ்தலத்திலே வெங்கடேஸ்வரன் கலியுக வரதனாக இருக்கக்கூடிய பெருமாளுக்கு நிகரான அனுகிரகமூர்த்தி வேறு எங்கும் இல்லை அப்படின்னு சொல்லக்கூடிய இந்த பகவானுடைய அனுகிரகத்தினாலேயும் காஞ்சி ஆரம்பிக்கப்பட்டு ஸ்கீம் வேதபாராயணம் நடந்து வருகிறது. அப்பேற்பட்ட இந்த வேதபாராயணத்தில் நமோ வெங்கடேசாய நமோ வெங்கடேசாய நமோ வெங்கடேசாய நமோ हि देवहूतमान् देवहूतमागुम् अश्वान् देवहूतमानिति देवहूतमान् अश्वागुम् अग्ने अग्ने रथीः रथीरिव इवेतीव निहोता होता पूर्व्यः पूर्व्यः सदः सद इति सदः उतनः नो देव देवदेवान् देवागुम् अच्छा अच्छा वोचः वोचो विदुष्टरः विदुष्टर इति विदुः तरः श्रद्विश्वा विश्वा वार्या वार्या कृधी कृधीति कृधी त्वगुंहा हयत् यद्यविष्ठ्य यविष्ठ्य सहसः सहसः सूनो सूनवाहुता आहुतेत्याहुता यज्ञियः ऋतावेद्युर्तावाः यज्ञियो भुवः भुव इति भुवः अयमग्निः अग्निः सहस्रिणः सहस्रिणो वाजस्य वाजस्य शतिनः शतिनस्पतिः पतिरिति पतिः मूर्धा कविः कविरयीणाम् रयीणामिति रयीणाम् तन्नेमिम् नेमिमृभवः ऋभवो यथा यथा आनमस्व नमस्व सहूतिभिः
सहूतिभिरिति सहूतिभिः नेदीयो यज्ञम् यज्ञमङ्गिरः अंगिर इत्यङ्गिरः तस्मै नूनमभिद्यवे अभिद्यवे वाचा अभिद्यव इत्यभिद्यवे वाचा विरूपनित्यया विरूपेति विरूपा नित्ययेति नित्यया वृष्णे चोदस्व सुष्टुतिमिति सुस्तुतिम् कमो उष्वित् स्विदस्य अस्य सेनयाग्नेः अग्नेरपाकचक्षसः अपाकचक्षस इत्यपाकचक्षसः पणिङ्गोषु स्तरामः इति स्तरामहे मानः नो देवानां विषः प्रस्नातिरिव प्रस्नातिरिति प्रस्नातिः इवोस्राः उस्रा इति युस्राः कृशन्न न हासुः हासुरग्नियाः अग्निया इत्यग्नियाः मानः न समस्य दूढ्यः परिद्वेषसो अगुंहतिः परिद्वेषस इति परिद्वेषसः अगुंहतिरित्यगुंहतिः नावमा आवधीत् वधीदिति वधीत् नमस्ते ते अग्ने ओजसे गृणन्ति देवकृष्टयः कृष्टय इति कृष्टयः अमित्रमर्दया अर्दयेत्यर्दया कुवित्सु सुनः नो गविष्ठयेऽग्ने गविष्टय इति गो इष्टये अग्ने संवेशिषो रयिम् संवेशिष इति संवेशिषः रयिमिति रयिम् उरुकृदित्युरुकृत् उरुणः न क्रुधीति क्रुधी मानः नो अस्मिन् महाधने परा महाधन इति महाधने भारभृद्यथा भारभृदिति भारभृत् यथेति यथा संवर्गमिति संवर्गम् सगुं रयिम् जयेति जया अस्मद्भिया अग्ने सिषक्तु दुच्छुनेति दुच्छुना वर्धानः नो अमवच्छवः अमवदित्यमवत् शव इति शवः यस्याजुषत्
अजुषन्नमस्विनः नमस्विनः शमीम् शमीमधुर्मखस्य अधुर्मखस्य वा अधुर्मखस्येत्यदुः मखस्य वेति वा तङ्घा घेत इदग्निः अग्निर्वृथा वृधावती अवतीत्यवती परस्या अधिसंवतः संवतो वरान् संवत इति संवतः अवरागो अभ्या आतरा तरेति तरा यत्राहम् अहमस्मि अस्मितान् तागु अवेत्यव विद्माहि हिते ते पुरा वयमग्ने अग्ने पितुर्यथा वसः अवस इत्यवसः अथा ते सुम्नमीमहे ईमह इतीमहे य उग्रः उग्र इव शर्यः तिग्मशृङ्गः शर्यहेति शर्यः तिग्मशृङ्गो न तिग्मशृङ्ग इति तिग्मशृङ्गः न वगुंसगः वगुंसग इति वगुंसगः अग्ने पुरः पुरो रुरोजिथ रुरोजिथेति रुरोजिथ सखायः संवह वः संयञ्चमिषम् इषग्स्तोमम् स्तोमम् चाग्नये अग्नय इत्यग्नये परिशिष्ठाय क्षितीनामूर्जः ऊर्जो नप्त्रे सहस्वत इति सहस्वते सगुं समिति सम् इत्युवसे युवसे वृषन्नग्ने अग्ने विश्वान्यर्यः अर्य एत्या इडस्पदे पदे समिध्यसे इध्यसे सः सनः नो वसून्याम् आभर भरेति भर प्रजापते सः प्रजापत इति प्रजापते स वेद सोमापूषणे मौ सोमापूषणेति सोमापूषणा इमौ देवाविति देवौ उषन्तस्त्वा हवामः उषन्तः समिधीमहि इधीमहीति धीमहि उषन्नुषतः उषत आवह वह पितॄन् हविषे अत्तव इत्यत्तवे त्वगुं सोम प्रचिकितः प्रचिकितो मनीषा प्रचिकित इति प्रचिकितः मनीषा त्वगुं रजिष्ठमनु नेषि पन्थामिति पन्थाम्
तव प्रणीति प्रणीति पितरः प्रणीतीति प्रणीति पितरो नः न इन्दो इन्दो देवेषु इन्दो इति इन्दो देवेषु रत्नम् रत्नमभजन्त अभजन्त धीराः धीरा इति धीराः त्वया हि हिनः नः पितरः पितरः सोम सोम पूर्वे पूर्वे कर्माणि कर्माणि चक्रुः चक्रुः पवमान पवमान धीराः धीरा इति धीराः वन्वन्नवातः अवातः परिधीन् परिधीगुंरप परिधीनिति परिधीन् अपोर्णो ऊर्णु वीरेभिः वीरेभिरश्वैः अश्वैर्मघवा मघवा भव मघवेति मघवा भवानः न इति नः त्वगुं सोम सोम पितृभिः पितृभिः संविधानः पितृभिरिति पितृभिः संविधानो नु संविधान इति संविधानः अनुद्यावा पृथिवी द्यावा पृथिवी आ द्यावा पृथिवी इति द्यावा पृथिवी आततन्थ ततन्थेति ततन्थ तस्मै ते त इन्दो इन्दो हविषा इन्दो इति इन्दो हविषा विधेम विधेम वयम् वयज्ञस्याम स्याम पतयः पतयो रयीणाम् रयीणामिति रयीणाम् अग्निष्वात्ताः पितरः अग्निष्वात्ता इत्यग्नि स्वात्ताः पितर आ एह इह गच्छत गच्छत सदः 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 सदत सदः सद इति सदः सदः सदत सुप्रणीतयः सुप्रणीतय इति सुप्रणीतयः अत्ता हवीगुंषि हवीगुंषि प्रयतानि प्रयतानि बर्हिषि प्रयतानीति प्रयतानि बर्हिष्यथा अथा रयिम् रयिगुं सर्ववीरम् सर्ववीरम् दधातन सर्ववीरमिति सर्ववीरम् दधातनेति दधातन बर्हिषदः पितरः बर्हिषद इति बर्हिषदः पितर ऊती ऊत्यर्वाग् अर्वागिमा इमावः वो हव्या हव्या चकृमा जुषध्वम् जुषध्वमिति जुषध्वम् ता आगत गतावसा अवसा शन्तमेन शन्तमेनाथ शन्तमेनेति शन्तमेन अथास्मभ्यम् अस्मभ्यगुंशम् अस्मभ्यमित्यस्मभ्यम् शय्योः योररपः अरपो दधात दधातेति दधात अहम् पितॄन् पितॄन् सुविदत्रामे सुविदत्रागुम् अवित्सि सुविदत्रानिति सुविदत्रान्
अवित्सि न पातं च विक्रमणं च विक्रमणमिति विक्रमणं च विष्णोरिति विष्णोः बर्हिषदो ये बर्हिषद इति बर्हिषदः ये स्वधया सुतस्य स्वधयेति स्वधया सुतस्य भजन्त पित्वस्ते त आगमिष्ठा इत्यागमिष्ठाः उपहूताः पितरः उपहूता इत्युपहूताः पितरः सोम्यासो बर्हिष्येषु निधिषु प्रियेषु निधिष्विति निधिषु प्रियेष्विति प्रियेषु गमन्तु ते त इह ब्रुवन्तु ते अस्मानित्यस्मान् ईरतामवरे उत्परासः उन्मध्यमाः पितरः सोम्यास इति सोम्यासः असूये य ईयुरवृकाः अवृका ऋतज्ञास्ते ऋतज्ञा इत्यृतज्ञाः तेनः अवन्तु पितरो हवेष्विति हवेषु इदं पितृभ्यो नमः पितृभ्य इति पितृभ्यः नमो अस्तु अस्त्वद्य ये पूर्वासो ये य उपरास ईयुरितीयुः ये पार्थिवे रजस्या आनिषत्ताः निषत्ता इति निसत्ताः ये वा नूनगो सुवृजनासु भिक्षु सुवृजनास्विति सुवृजनासु भिक्ष्विति भिक्षु अथा यथा नः पितरः परासः प्रत्रासो ऋतमाशुषाणाः आशुषाणा इत्याशुषाणाः शुचीत् अयन् दीधितिमुक्थशासः उक्थशासः क्षमा उक्थशास इत्युक्थशासः क्षामा भिन्दन्तो अरुणीरप व्रन्निति व्रन् यदग्ने कव्यवाहन पितॄन् कव्यवाहनेति कव्यवाहन पितॄन् यक्ष्यता ऋतावृध इत्यर्थवृधः प्रच च हव्यानि वक्ष्यसि देवेभ्यः
देवेभ्यश्च च पितृभ्यः पितृभ्य आ पितृभ्य इति पितृभ्यः एत्या त्वमग्ने अग्न ईडितः ईडितो जातवेदः जातवेदो वाट् जातवेद इति जातवेदः अवाढव्यानि हव्यानि सुरभीणि सुरभीणि कृत्वा कृत्वेति कृत्वा प्रादाः अदाः पितृभ्यः पितृभ्यः स्वधया पितृभ्य इति पितृभ्यः स्वधया ते स्वधयेति स्वधया ते अक्षन् अक्षन्नद्धि अद्धि त्वं देव देव प्रयता प्रयता हवीगुंषि प्रयतेति प्रयता हवीगुंषीति हवीगुंषि मातली कव्यैः कव्यैर्यमः यमो अंगिरोभिः अंगिरोभिर्बृहस्पतिः अंगिरोभिरित्यंगिरः भिः बृहस्पतिर्ऋक्वभिः ऋक्वभिर्वावृधानः ऋक्वभिरित्यर्क्वभिः वावृधान इति वावृधानः यागश्च च देवाः देवा वावृधुः वावृधुर्ये ये च देवान् देवान् स्वाहा स्वाहान्ये अन्ये स्वधया स्वधयान्ये स्वधयेति स्वधया अन्ये मदन्ति मदन्तीति मदन्ति इमै यम यमप्रस्तरम् प्रस्तरमा प्रस्तरमिति प्रस्तरम् आहि हि सीद सीदाङ्गिरोभिः अंगिरोभिः पितृभिः अंगिरोभिरित्यंगिरः भिः पितृभिः संविधानः पितृभिरिति पितृभिः संविधान इति संविधानः आत्वा त्वा मन्त्राः मन्त्राः कविशस्ताः कविशस्ता वहन्तु कविशस्ता इति कविशस्ताः वहन्त्वेना एना राजन् राजन् हविषा हविषा मादयस्व मादयस्वेति मादयस्व अंगिरोभिरा अंगिरोभिरित्यंगिरः भिः आगहि गहि यज्ञियेभिः यज्ञियेभिर्यम यम वैरूपैः वैरूपैरिह इह मादयस्व मादयस्वेति मादयस्व अंगिरोभिरा विवस्वन्दगुं हुवे हुवे यः यः पिता पिता ते अस्मिन् अस्मिन् यज्ञः यज्ञे बर्हिषि बर्हिष्या आनिषद्य निषद्येति निषद्य अंगिरसो नः पितरः पितरो नवग्वाः नवग्वा अथर्वाणः अथर्वाणो भृगवः भृगवः सोम्यासः सोम्यास इति सोम्यासः तेषां वयगुं सुमतौ सुमतौ यज्ञियानाम् सुमताविति सुमतौ यज्ञियानामपि अपि भद्रे
भद्रे सौमनसे सौमनसे स्याम स्यामेति स्याम ॐ प्रजापतिरेषा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वम् यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतो ज्यायागश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदैत्पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म इद्मः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्त समिधः कृताः देवा यद्यज्ञम् तन्वानाः अबध्नन् पुरुषम् पशुम् तं यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतम् वृषदाज्यम् पशुगस्ताविश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावो हजज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहू कावूरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहूराजन्यः कृतः ऊरू तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौ समवर्तत पद्भ्याम् भूमिर्दिशः श्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्च तस्रः
तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकम् महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तात् तमेवम् विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनाम् पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचम् ब्राह्मम् जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टम् मनिषाण अमुम् मनिषाण सर्वम् मनिषाण स्रशीर्षम् देवम् विश्वाक्षम् विश्वशम्भुवम् विश्वन्नारायणम् देवमक्षरम् परमम् पदम् विश्वतः परमान्नित्यम् विश्वन्नारायणगुम् हरिम् विश्वमेवेदम् पुरुषस्तद्विश्वमुपजीवति पतिम् विश्वस्यात्मेश्वरगुम् शाश्वतगुम् शिवमच्युतम् नारायणम् महाज्ञेयम् विश्वात्मानम् परायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरम् ब्रह्म तत्त्वन्नारायणः परः नारायणपरो ध्याता ध्यानम् नारायणः परः यच्च किञ्चित् जगत् सर्वम् दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायणस्थितः अनन्तमव्ययम् कविगुम् समुद्रेऽन्तम् विश्वशम्भुवम् पद्मकोशप्रतीकाशगुम् हृदयम् चाप्यधोमुखम् अधो निश्यावितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलम् भाति विश्वस्यायतनम् महत् सन्ततगुम् शिलाभिस्तुलम् भत्याकोशसन्निभम् तस्यान्ते सुशिरगुम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः सोऽग्रभुग्विभजन् तिष्ठन्नाहारमजरः कविः
तिर्यगूर्ध्वमधः शायीरश्मयस्तस्य सन्तता सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्थाद्विद्युल्लेखे वभास्वरा नीवारशूकवत्तन्वी पीताभास्वत्यणूपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्रः सोऽक्षरः परमस्वराट् ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् वीर्याणि प्रवोचय्यः पार्थिवानि विममेरजागुंसि यो अस्कभायदुत्तरमु सधस्थम् विचक्रमाणस्त्रेधोरुगायो विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोऽस्न्यत्रे स्थो विष्णोस्योरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे शान्तिः शान्तिः श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् गोविन्द हरि गोविन्द गोविन्द हरि गोविन्द